श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सप्तमः सर्गः। सप्तमः सर्गः। पुष्पकदर्शनम्। पुष्पकदर्शनम्। सवेश्मजालं बलवान् ददर्श। सवेश्मजालं बलवान् ददर्श। सवेश्मजालं बलवान् ददर्श। सवेश्मजालं बलवान् ददर्श। व्यासक्तवैदूर्यसुवर्णजालम्। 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 यथा महत्प्रावृषिमेघजालम्। यथा महत्प्रावृषिमेघजालम्। यथा महत्प्रावृषिमेघजालम्। यथा महत्प्रावृषिमेघजालम्। विद्युत्पिनद्धं सविहङ्गजालम्। विद्युत्पिनन्दं सविहङ्गजालम्। विद्युत्पिनद्धं सविहङ्गजालम्। विद्युत्पिनन्दं सविहङ्गजालम्। सवेश्मजालं बलवान् ददर्श। व्यासक्तवैडूर्यसुवर्णजालम्। यथा महत्प्रावृषिमेघजालम्। विद्युत्पिनन्दं सविहङ्गजालम्। निवेशनानां विविधाश्च शालाः। निवेशनाना विविधाश्च शालाः। निवेशनानां विविधाश्च शालाः। निवेशनाना विविधाश्च शालाः। प्रधानशङ्खायुधचापशालाः। प्रधानशङ्कायुधचापशालाः। प्रधानशङ्खायुधचापशालाः। प्रधानशङ्कायुधचापशालाः। मनोहराश्चापि पुनर्विशाला। मनोहराश्चापि पुनर्विशाला। मनोहराश्चापि पुनर्विशाला। मनोहराश्चापि पुनर्विशाला। ददर्श वेश्मादृशु चन्द्रशालाः। ददर्श वेश्मादृशु चन्द्रशालाः। ददर्श वेश्मादृशु चन्द्रशालाः। ददर्श वेश्मादृशु चन्द्रशालाः। निवेशनानां विविधाश्च शालाः। प्रधानशङ्कायुधचापशालाः। मनोहराश्चापि पुनर्विशाला। ददर्श वेश्मादृशु चन्द्रशालाः। गृहाणि नानावसुराजितानि। गृहाणि नानावसुराजितानि। गृहाणि नानावसुराजितानि। गृहाणि नानावसुराजितानि। देवासुरैश्चापि सुपूजितानि। देवासुरैश्चापि सुपूजितानि। देवासुरैश्चापि सुपूजितानि। देवासुरैश्चापि सुपूजितानि। सर्वैश्च दोषैः परिवर्जितानि। सर्वैश्च दोषैः परिवर्जितानि। सर्वैश्च दोषैः परिवर्जितानि। सर्वैश्च दोषैः परिवर्जितानि। कपिर्ददर्श स्वबलार्जितानि। कपिर्ददर्श स्वबलार्जितानि। कपिर्ददर्श स्वबलार्जितानि। कपिर्ददर्श स्वबलार्जितानि। गृहाणि नानावसुराजितानि। देवासुरैश्चापि सुपूजितानि। सर्वैश्च दोषैः परिवर्जितानि। कपिर्ददर्श स्वबलार्जितानि। तानि प्रयत्नाभिसमाहितानि। तानि प्रयत्नाभिसमाहितानि। तानि प्रयत्नाभिसमाहितानि। तानि प्रयत्नाभिसमाहितानि। मयेन साक्षादिव निर्मितानि। मयेन साक्षादिव निर्मितानि। मयेन साक्षादिव निर्मितानि। मयेन साक्षादिव निर्मितानि। महीतले सर्वगुणोत्तराणि। महीतले सर्वगुणोत्तराणि। महीतले सर्वगुणोत्तराणि। महीतले सर्वगुणोत्तराणि। ददर्श लङ्काधिपतेर्गृहाणि। ददर्श लङ्काधिपतेर्गृहाणि। ददर्श लङ्काधिपतेर्गृहाणि। ददर्श लङ्काधिपतेर्गृहाणि। तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि। महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि। ततो ददर्शोच्छ्रितमेघरूपम्। ततो ददर्शोच्छ्रितमेघरूपम्। ततो ददर्शोच्छ्रितमेघरूपम्। ततो ददर्शोच्छ्रितमेघरूपम्। मनोहरं काञ्चनचारुरूपम्। मनोहरं काञ्चन चारुरूपम्। मनोहरं काञ्चनचारुरूपम्। मनोहरं काञ्चन चारुरूपम्। रक्षोधिपस्यात्मबलानुरूपम्। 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 गृहोत्तमं ह्यप्रतिरूपरूपम्। गृहोत्तमं ह्यप्रतिरूपरूपम्। गृहोत्तमं ह्यप्रतिरूपरूपम्। गृहोत्तमं ह्यप्रतिरूपरूपम्। ततो ददर्शोचितमेकरूपम् मनोहरं काञ्चन चारुरूपम्। रक्षोधिपस्यात्मबलानुरूपम् गृहोत्तमं ह्यप्रतिरूपरूपम्। महीतले स्वर्गमिव प्रकीर्णम्। महीतले स्वर्गमिव प्रकीर्णम्। महीतले स्वर्गमिव प्रकीर्णम्। महीतले स्वर्गमिव प्रकीर्णम्। श्रिया ज्वलन्तं बहुरत्नकीर्णम्। श्रिया ज्वलन्तं बहुरत्नकीर्णम्। श्रिया ज्वलन्तं बहुरत्नकीर्णम्। श्रिया ज्वलन्तं बहुरत्नकीर्णम्। नानातरूणां कुसुमावकीर्णम्। नानातरूणां कुसुमावकीर्णम्। नानातरूणां कुसुमावकीर्णम्। नानातरूणां कुसुमावकीर्णम्। गिरेरिवाग्रं रजसावकीर्णम्। गिरेरिवाग्रं रजसावकीर्णम्। गिरेरिवाग्रं रजसावकीर्णम्। गिरेरिवाग्रं रजसावकीर्णम्। महीतले स्वर्गमिव प्रकीर्णम्। श्रिया ज्वलन्तं बहुरत्नकीर्णम्। नानातरूणां कुसुमावकीर्णम्। गिरेरिवाग्रं रजसावकीर्णम्। नारी प्रवेकैरिव दीप्यमानम्। नारी प्रवेकैरिव दीप्यमानम्। नारी प्रवेकैरिव दीप्यमानम्। नारी प्रवेकैरिव दीप्यमानम्। तटिद्भिरम्भोदवदर्च्यमानम्। तटिद्भिरम्बोदवदर्च्यमानम्। तटिद्भिरम्भोदवदर्च्यमानम्। तटिद्भिरम्बोदवदर्च्यमानम्। हंसप्रवेकैरिव वाह्यमानम्। हंसप्रवेकैरिव वाह्यमानम्। हंसप्रवेकैरिव वाह्यमानम्। हंसप्रवेकैरिव वाह्यमानम्। श्रिया युतं खे सुकृतां विमानम्। श्रियायुतं खे सुकृतां विमानम्। श्रियायुतं खे सुकृतां विमानम्। श्रियायुतं खे सुकृतां विमानम्। नारी प्रवेकैरिव दीप्यमानम्। तडिद्भिरम्बोदवदर्च्यमानम्। हंसप्रवेकैरिव वाह्यमानम्। श्रियायुतं खे सुकृतां विमानम्। यथा नगाग्रं बहुधातु चित्रम्। यथा नगाग्रं बहुधातु चित्रम्। यथा नगाग्रं बहुधातु चित्रम्। यथा नगाग्रं बहुधातु चित्रम्। यथा नभश्च ग्रहचन्द्रचित्रम्। यथा नभश्च ग्रहचन्द्रचित्रम्। यथा नभश्च ग्रहचन्द्रचित्रम्। यथा नभश्च ग्रहचन्द्रचित्रम्। ददर्श युक्तीकृतमेघचित्रम्। ददर्श युक्तीकृतमेकचित्रम्। ददर्श युक्तीकृतमेघचित्रम्। ददर्श युक्तीकृतमेकचित्रम्। विमानरत्नं बहुरत्नचित्रम्। विमानरत्नं बहुरत्नचित्रम्। विमानरत्नं बहुरत्नचित्रम्। विमानरत्नं बहुरत्नचित्रम्। यथा नगाग्रं बहुधातु चित्रम्। यथा नभश्च ग्रहचन्द्रचित्रम्। ददर्श युक्तीकृतमेकचित्रम्। विमानरत्नं बहुरत्नचित्रम्। महीकृता पर्वतराजिपूर्णा। महीकृता पर्वतराजिपूर्णा। महीकृता पर्वतराजिपूर्णा। महीकृता पर्वतराजिपूर्णा। शैलाकृता वृक्षवितानपूर्णा। शैलाकृता वृक्षवितानपूर्णा। शैलाकृता वृक्षवितानपूर्णा। शैलाकृता वृक्षवितानपूर्णा। वृक्षाकृता पुष्पवितानपूर्णाः। वृक्षाकृता पुष्पवितानपूर्णाः। वृक्षाकृता पुष्पवितानपूर्णाः। वृक्षाकृता पुष्पवितानपूर्णाः। पुष्पं कृतं केसरपत्रपूर्णम्। पुष्पं कृतं केसरपत्रपूर्णम्। पुष्पं कृतं केसरपत्रपूर्णम्। पुष्पं कृतं केसरपत्रपूर्णम्। महीकृता पर्वतराजिपूर्णा। शैलाकृता वृक्षवितानपूर्णा। वृक्षाकृता पुष्पवितानपूर्णाः। पुष्पं कृतं केसरपत्रपूर्णम्। कृतानि वेश्मानि च पाण्डराणि। कृतानि वेश्मानि च पाण्डराणि। कृतानि वेश्मानि च पाण्डराणि। कृतानि वेश्मानि च पाण्डराणि। तथा सुपुष्पाण्यपि पुष्कराणि। तथा सुपुष्पाण्यपि पुष्कराणि। तथा सुपुष्पाण्यपि पुष्कराणि। तथा सुपुष्पाण्यपि पुष्कराणि। पुनश्च पद्मानि सकेसराणि। पुनश्च पद्मानि सकेसराणि। पुनश्च पद्मानि सकेसराणि। पुनश्च पद्मानि सकेसराणि। धन्यानि चित्राणि तथा वनानि। धन्यानि चित्राणि तथा वनानि। धन्यानि चित्राणि तथा वनानि। धन्यानि चित्राणि तथा वनानि। कृतानि वेश्मानि च पाण्डराणि। तथा सुपुष्पाण्यपि पुष्कराणि। पुनश्च पद्मानि सकेसराणि। धन्यानि चित्राणि तथा वनानि। पुष्पाह्वयं नाम विराजमानम्। पुष्पाह्वयं नाम विराजमानम्। पुष्पाह्वयं नाम विराजमानम्। पुष्पाह्वयं नाम विराजमानम्। रत्नप्रभाभिश्च विघूर्णमानम्। रत्नप्रभाभिश्च विघूर्णमानम्। रत्नप्रभाभिश्च विघूर्णमानम्। रत्नप्रभाभिश्च विघूर्णमानम्। वेश्मोत्तमानामपि चोच्यमानम्। वेश्मोत्तमानामपि चोच्यमानम्। वेश्मोत्तमानामपि चोच्यमानम्। वेश्मोत्तमानामपि चोच्यमानम्। महाकपिस्तत्र महाविमानम्। महाकपिस्तत्र महाविमानम्। महाकपिस्तत्र महाविमानम्। महाकपिस्तत्र महाविमानम्। पुष्पाह्वयं नाम विराजमानम्। रत्नप्रभाभिश्च विघूर्णमानम्। वेश्मोत्तमानामपि चोच्यमानम्। महाकपिस्तत्र महाविमानम्। कृताश्च वैढूर्यमहाविहङ्गा। कृताश्च वैडूर्यमया विहङ्गा। कृताश्च वैढूर्यमया विहङ्गा। कृताश्च वैडूर्यमया विहङ्गा। रूप्य। रूप्यप्रवालैश्च यथा विहङ्गाः। रूप्यप्रवालैश्च यथा विहङ्गाः। रूप्यप्रवालैश्च यथा विहङ्गाः। रूप्यप्रवालैश्च यथा विहङ्गाः। चित्राश्च नानावसुभिर्भुजङ्गा। चित्राश्च नानावसुभिर्भुजङ्गा। चित्राश्च नानावसुभिर्भुजङ्गा। चित्राश्च नानावसुभिर्भुजङ्गा। जात्यानुरूपास्तुरगाशुभाङ्गाः। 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 कृताश्च वैडूर्यमया विहङ्गा। रूप्यप्रवालैश्च यथा विहङ्गाः। चित्राश्च नानावसुभिर्भुजङ्गा। जात्यानुरूपास्तुरगाशुभाङ्गाः। प्रवालजाम्बूनदपुष्पपक्षाः। प्रवालजाम्बूनदपुष्पपक्षाः। सलीलमावर्जितजिह्मपक्षाः। सलीलमावर्जितजिह्मपक्षाः। प्रवालजाम्बूनदपुष्पपक्षाः। प्रवालजाम्बूनदपुष्पपक्षाः। सलीलमावर्जितजिह्मपक्षाः। सलीलमावर्जितजिह्मपक्षाः। कामस्य साक्षादिव भान्ति पक्षाः। कामस्य साक्षादिव भान्ति पक्षाः। कामस्य साक्षादिव भान्ति पक्षाः। कामस्य साक्षादिव भान्ति पक्षाः। कृता विहङ्गा सुमुखा सुपक्षाः। कृता विहङ्गा सुमुखा सुपक्षाः। कृता विहङ्गा सुमुखा सुपक्षाः। कृता विहङ्गा सुमुखा सुपक्षाः। प्रवालजाम्बूनदपुष्पपक्षाः। सलीलमावर्जितजिह्मपक्षाः। कामस्य साक्षादिव भान्ति पक्षाः। कृता विहङ्गा सुमुखा सुपक्षाः। नियुज्यमानास्तु गजासु हस्ताः। नियुज्यमानास्तु गजासु हस्ताः। नियुज्यमानास्तु गजासु हस्ताः। नियुज्यमानास्तु गजासु हस्ताः। सकेसराश्चोत्पलपत्रहस्ताः। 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 बभूव देवी च कृता सुहस्ता। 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 लक्ष्मीस्तथा पद्मिनि पद्मिहस्ता। लक्ष्मी सदा पद्मिनि पद्मिहस्ता। लक्ष्मीस्तथा पद्मिनि पद्मिहस्ता। लक्ष्मी सदा पद्मिनि पद्मिहस्ता। नियुज्यमानास्तु गजासु हस्ताः। सकेसराश्चोत्पलपत्रहस्ताः। बभूव देवी च कृता सुहस्ता। लक्ष्मी सदा पद्मिनि पद्मिहस्ता। इतीव तद्गृहम् अभिगम्य शोभनम्। इतीव तद्गृहम् अभिगम्य शोभनम्। इतीव तद्गृहम् अभिगम्य शोभनम्। इतीव तद्गृहम् अभिगम्य शोभनम्। सविस्मयो नगमिव चारुशोभनम्। सविस्मयो नगमिव चारुशोभनम्। सविस्मयो नगमिव चारुशोभनम्। सविस्मयो नगमिव चारुशोभनम्। पुनश्च तत्परमसुगन्धिसुन्दरम्। पुनश्च तत्परमसुगन्धिसुन्दरम्। पुनश्च तत्परमसुगन्धिसुन्दरम्। पुनश्च तत्परमसुगन्धिसुन्दरम्। हिमात्यये नगमिव चारुकन्दरम्। हिमात्यये नगमिव चारुकन्दरम्। हिमात्यये नगमिव चारुकन्दरम्। हिमात्यये नगमिव चारुकन्दरम्। इतीव तद्गृहमभिगम्य शोभनम्। सविस्मयो नगमिव चारुशोभनम्। पुनश्च तत्परमसुगन्धिसुन्दरम्। हिमात्यये नगमिव चारुकन्दरम्। ततः सतां कपिरभिपत्य पूजिताम्। ततः सतां कपिरभिपत्य पूजिताम्। ततः सतां कपिरभिपत्य पूजिताम्। ततः सतां कपिरभिपत्य पूजिताम्। शरन्पुरीं दशमुखबाहुपालिताम्। शरन्पुरीं दशमुखबाहुपालिताम्। शरन्पुरीं दशमुखबाहुपालिताम्। शरन्पुरीं दशमुखबाहुपालिताम्। अदृश्यतां जनकसुतां सुपूजिताम्। अदृश्यतां जनकसुतां सुपूजिताम्। अदृश्यतां जनकसुतां सुपूजिताम्। अदृश्यतां जनकसुतां सुपूजिताम्। सुदुःखितपतिगुणवेगनिर्जिताम्। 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 ततः सतां कपिरभिपत्य पूजिताम्। चरन्पुरीं दशमुखबाहुपालिताम्। अदृश्यतां जनकसुतां सुपूजिताम्। सुदुःखितपतिगुणवेगनिर्जिताम्। ततस्तदा बहुविधभावितात्मनः। ततस्तदा बहुविधभावितात्मनः। ततस्तदा बहुविधभावितात्मनः। ततस्तदा बहुविधभावितात्मनः। कृतात्मनो जनकसुतां सुवर्त्मनः। कृतात्मनो जनकसुतां सुवर्त्मनः। कृतात्मनो जनकसुतां सुवर्त्मनः। कृतात्मनो जनकसुतां सुवर्त्मनः। अपश्यतो भवदति दुःखितं मनः। अपश्यतो भवदति दुःखितं मनः। अपश्यतो भवदति दुःखितं मनः। अपश्यतो भवदति दुःखितं मनः। सुचक्षुष प्रविचरतो महात्मनः। सुचक्षुष प्रविचरतो महात्मनः। सुचक्षुषः प्रविचरतो महात्मनः। सुचक्षुष प्रविचरतो महात्मनः। ततस्तदा बहुविधभावितात्मनः। कृतात्मनो जनकसुतां सुवर्त्मनः। अपश्यतो भवदति दुःखितं मनः। सुचक्षुष प्रविचरतो महात्मनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे पुष्पकदर्शनं नाम सप्तमः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्तिकी जय।